सुप्रभातं स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। नवमकक्षायां पञ्चमः पाठः सूक्तिमौक्तिकं पठन्तः स्मः। सूक्तीनां मौक्तिकं सूक्तिमौक्तिकं सु उक्तिः सूक्तिः भवति। अस्मिन् पाठे अस्माभिः विभिन्नेभ्यः ग्रन्थेभ्यः सूक्तयः सम्पादिताः सन्ति। तेषां विवरणम् अत्र दत्तं वर्तते। वृत्तं यत्नेन संरक्षेत् वित्तमेति च याति च अक्षीणो वित्ततक्षीणो वृत्ततस्थो हतो हतः। इयं सूक्तिः मनुस्मृतेः स्वीकृता अस्ति। श्रूयतां धर्मसर्वस्वं श्रुत्वा चैवावधार्यताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत्। इयं सूक्तिः विदुरनीतेः स्वीकृता वर्तते। तृतीया सूक्तिः प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। इयं सूक्तिः चाणक्यनीतेः स्वीकृता वर्तते। पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाहाः परोपकाराय सतां विभूतयः। इयं सूक्तिः सुभाषितरत्नभाण्डागारात् स्वीकृता वर्तते। पञ्चमसूक्तिः गुणेष्वेव हि कर्तव्यः प्रयत्नः पुरुषैः सदा गुणयुक्तो दरिद्रोऽपि नेश्वरैरगुणैः समः इति। आरंभगुर्वी क्षैणी क्रमेण लघ्वी पुनरावृद्धिमती च पश्चात् दिनस्य पूर्वार्ध परार्ध भिन्ना छायेव मैत्री खलसज्जनानाम् इति सूक्तिः नीतिशतकात् स्वीकृता वर्तते। यत्र कुत्रापि गता भवेयुः हंसा महीमण्डलमण्डनाय हानिस्तु तेषां हि सरोवराणां येषां मरालैः सह विप्रयोगः इति सप्तमसूक्तिः भामिनी विलासात् स्वीकृता वर्तते। गुणागुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः आस्वाद्यतोयाः प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः। इयं सूक्तिः हितोपदेशात् स्वीकृता अस्ति। अद्य अष्टमसूक्तिं पठामः। गुणागुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः आस्वाद्यतोयाः प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः। एषा सूक्तिः अस्माभिः अष्टम्यां कक्षायामपि पठिता आसीत्। तत्र कश्चन परिवर्तनं किञ्चित् परिवर्तनम् आसीत्। दट् वास् सुस्वादुतोयाः प्रवहन्ति नद्यः इति आसीत्। अद्य तु आस्वाद्यतोयाः इति परिवर्तनम् अत्र दृश्यते। गुणाः उत्तमाः गुणाः गुणज्ञेषु यः गुणं जानाति सः गुणज्ञः। गुणं जानाति इति गुणज्ञः, गणितं जानाति इति गणितज्ञः, संस्कृतं जानाति इति संस्कृतज्ञः इतिवत् गुणाः गुणज्ञेषु गुणाः भवन्ति। यः गुणवान् भवति सः एव गुणानां मूल्यं जानाति। One who knows the value of the qualities, when the qualities meet such a person, they only become the qualities. Guna gunagneshu guna bhavanti te nirgunam prapya bhavanti doshaha. If somebody doesn't know the value of the qualities, if the qualities are with such a person, they will become the mistakes, doshaha. They become the mistake. Aswadyatoyaha pravahanti nadyaha. The rivers, when they flow, when the water flows in the river, it becomes very tasty. But the same water, after joining the ocean, it becomes not drinkable. Not drinkable. We cannot drink the ocean water.
But the same water, when it is in the river, it is very tasty to drink. Likewise, the qualities, when you are with the good person, he understands what the difficulty you are facing, and he understands how much difficulty you are facing. Is it not? When parade is there, one who knows the difficulty of parade, how to do, it is not the one day affair. He appreciates your efforts. One who doesn't know about the parade, ये क्या है पैर ऊपर नीचे कर रहा है. That means he is not giving value. That means he doesn't know the value of that. Just like we have seen that the tribals in the mountains, they daily take the sandalwood as a fuel because they don't know the value of the sandalwood. That's why they cook with the sandalwood fuel. But whereas sandalwood matters in thousands and lakhs, it is very precious. One who doesn't know its value, he doesn't make good use of that. That's what we have to learn from this Subhashita. Gunaha, good qualities. Gunagneshu, the people who knows about the qualities. When the qualities meet with the person who knows the values of the qualities will become the qualities. If same qualities are meeting with the person who doesn't know about the value, the same qualities become the mistake. Aswadyatoyaha, example is very good example is given. The water is the same. If it flows in the river, it will be very tasty to drink and use. Whereas the same water joins the ocean, you cannot drink the water. Gunaha shabdartham vadami. Gunaha uttamaha gunaha. Gunagnah gunam janati iti gunagnah teshu gunagneshu. Gunaha bhavanti. ते नाम ते गुणाः निर्गुणं गुणस्य अभावः यस्य समीपे गुणाः न भवन्ति तादृशं प्राप्य प्र अधिकम् आप अधिकं ल्यप् प्रत्ययः व्याकरणांशः अतीव मुख्यः भवति. प्र इति उपसर्गः, आप इति धातुः, ल्यप् प्रत्ययः भवति. निर्गुणं प्राप्य दोषाः भवन्ति. गुणाः निर्गुणं प्राप्य दोषाः भवन्ति. गुणाः इत्यस्य विलोमपदं दोषाः इति भवति. आस्वाद्य, आ अधिकं स्वाद् अधिकं ल्यप् प्रत्ययः. आस्वाद्य, आस्वादयित्वा, सम्यक् पीत्वा. तोयः, वेरी इंपॉर्टेंट. तोयः, प्लीज नोट डाउन. तोयः नाम जलम. तोयः जलम. आपः सलिलम उदकम. प्रवहन्ति नद्यः. नद्यः प्रवहन्ति. नदी नद्यौ नद्यः प्रवहन्ति इति क्रियापदस्य कर्तृपदं किम् इति पृच्छन्ति. तदानीं नद्यः इति लेखनीयम्. नदी इत्यस्य पर्यायपदं किम्? तटिनी, तरंगिणी इति नदी इत्यस्य पर्यायपदं भवति. समुद्रं, समुद्रः इत्यस्य पर्यायपदं सागरः, जलधिः, ऊधधिः इति. पुनः अत्र पश्यन्तु. आसाद्य, see here, both are there. आस्वाद्य and आसाद्य. आ अधिकं साद् अधिकं ल्यप् प्रत्ययः. उभयत्रापि ल्यप् प्रत्ययः अस्ति. आ अधिकं साद् अधिकं ल्यप् प्रत्ययः. भवन्त्यपेयाः. भवन्त्यपेयाः कथं लेखनीयं? भवन्त्यपेयाः. भवन्ति अधिकम् अपेयाः. भवन्ति अधिकम् अपेयाः. एकं पश्यामः, प्रयत्नं कुर्मः.
नूतनप्रयत्नं कुर्वन् अस्मि अहम् अत्र ति Sir, what is the meaning of roasting, sir? meaning of Roasting, sir. roasting. Yes, sir. How? अरे रोस्टिंग मतलब किसी को मतलब क्या नाम से कोई अगर कोई चीज तुमको बोला है तो उसके बारे में उसको उल्टा जवाब देना। Ah, अपेयाः एतद् ज्ञातमस्ति भवद्भिः? यण् सन्धिः अस्ति। Are you getting? So you should write like this. भवन्ति अधिकम् अपेयाः भवन्त्यपेयाः यण् सन्धिः भवति। कौटिल्यम् इति वदामः, कुटिलता कुटिलबुद्धिः इति खलु। भवान् यत् पृच्छति कुटिलबुद्धिः इति वदामः। यथा जम्बूकः कुटिलः स्वभावः भवति। ज्ञातम्? अत्र नारायणपण्डितेन लिखितम् अस्ति हितोपदेशः। हितादिकम् उपदेशः हितोपदेशः भवति। स्पष्टमस्ति? अग्रे चलामः। सर हाँ sir in last after every sloka sir it is written hitupadesah niti satakam nechpatikam. these What are is that, sir? these are the granthas from where that is taken. This shloka is taken from Manusmriti. Second Sir, shloka is taken from Viduraniti. These sir, are this the will be asked in exam, sir. huh? No, no, it Will is be not. asked. No, no, it is for the No. knowledge. Just you should know that these are all the books. Understood? This is taken from there. Chanakya Niti is written by Chanakya. Subhashita Ratna Bhandagara is like a dictionary of shlokas in Sanskrit. And as I explained you yesterday, Mrichakatikam is a drama. Understood? Then Niti Shatakam, as I told you, Bhartruhari has written the Niti Shatakam. Bhamini Vilasa is another book. Then Hitopadesha is written by Narayana Pandita. Many times you get confusion, as Panchatantram is written by Vishnu Sharma. Hitopadesha is written by Narayana Sharma. It looks like Panchatantra, Hitopadesha. So this shloka is taken from Hitopadesha. Gnatam? I hope you understood. अस्तु अद्य एकैकः सर्वान् श्लोकान् पठिष्यति. शिवम राज पठतु प्रथमम्. Yes, sir. वृत्तं यत्नेन संरक्षेद वित्मेति च याति च अक्षिणो वित्ततः क्षिणो वृत्तस्तु हतो हतः श्रूयतां धर्मसर्वस्वं श्रुत्वा चैवाव वर्धयर्ताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत् प्रिय वाक्य प्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचने का दरिद्रता पिबन्ति नद्यः स्वमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षा नादन्ति सस्यं खलु वारिवाः परोपकाराय सतां विभूतयः गुणे स्वेव हि कर्तव्यः प्रयत्नः पुरुषः सदा गुणयुक्तो दरिद्रोऽपि नेश्वरैर्गुणः समः आरंभ गुर्वीक्षयण्डी क्रमेण लब्ध्वी पुरा वृद्धिमति च पश्चात् दिनस्य पूर्वार्ध परार्धिभिन्ना छायवे मैत्री खल सज्जनानां छायेव यत्रापि छायव मैत्री खल सज्जनानां
यत्रापि कुत्रापि गता भवेयु हिंसा हमसा महिमंडल मंडन हंसा. Sir, it is ra भ is भवेयुर हमसा. हंसा हयुर हंसा महिमंडल मंडनाय हानिस्तु तेषां हि सरोवराणां येषां मरैलः सह विप्रयोगः गुणा गुणगेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः आस्वाद्य तोया प्रवन्ति नद्यः समुद्रमासाद्य भवन्ते पेयः. समीचीनम्, उत्तमं, सम्यक् पठितम्. अनन्तरं Sir, भरत् this पठतु. pre-vakya pradhanena, sir, last in 7th class, I think so it was there. Yes, yes, yes. Pre-vakya. Yes. हा. पठतु वा भरतः? वृत्तं यत्नेन संरक्षेत् वित्तमेति च याति च अक्षीणो वित्ततः क्षीणो वृततस्तु हतो हतः श्रूयतां धर्म सर्वस्वं श्रुत्वा क्षयावदात् आत्मनाः प्रतिकूलानि परेषां न समाचरेत्. प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचनेका दरिद्रता. पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षस्य नादन्ति सस्यं खलु वारिवाः परोपकाराय सतां विभूतयः. गुणेष्वेव हि कर्तव्यः प्रयत्नः पुरुषैः सदा. गुणयुक्तो दरिद्रोऽपि नेश्वरैरगुणैः समः. नेश्वरैरगुणैः समः. अस्माम्बगुर्वी आरम्भगुर्वी. आरम्भगुर्वी क्षीणे क्रमेण लघ्वी पुरा वर्धमति च पश्चात् दिनस्य पूर्वार्ध परार्ध भिन्न चायेव मैत्री कलसज्जनानां. यत्रापि कुत्रापि गता भवेयु हंसा महिमण्डला मण्डनाय हानिस्तु तेषां हि सरोवराणां येषां मरलैः सह विप्रयोगः. गुणागुणात्मेषु गुणा भवन्ति ते भवन्ति दोषः अस्वादयोः प्रभवन्ति नद्यः समुद्रमासाद्य भवन्तोऽप्यः. समीचीनं. नेक्स्ट पीयूष पठतु. एकं क्षणं. हा. पीयूष. Yes, sir. हा, पठतु. वृत्तं यत्नेन संरक्षेत् वित्तमेति च याति च अक्षीणो वित्तः क्षीणो वृत्ततस्तु हतो हतः श्रूयतां धर्मस्त्वं श्रुत्वा चैव धार्यताम् आत्मनः प्रतिकूलानि प्रेषां न समाचरेत्. प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचनेका दरिद्रता. पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाणि नादन्ति सस्यं खलु वरिवारः परोपकाराय सतां विभूतयः. वारिवाहाः. वारिवाहा गुणसेवी हि कर्तव्य प्रयत्नः पुरुषैः सदा. गुणयुक्तो दरिद्रोऽपि नैश्वरैरगुणैः समः. आरम्भ गुर्वी शयनी क्रमेण लघ्वी पुरा वृद्धिमति च पश्चात् दिनस्य पूर्वार्ध भिन्नः छात्रमेति खल्यसज्जनानां. छायेव मैत्री. छायेव मैत्री खलसज्जनानां. यत्रापि कुत्रापि गता भवेयु हंसः महिमण्डलमण्डनाय हानिस्तु तेषां हि सरोवराणां येषां मारलैः सह विप्रयोगः. गुणागुणेषु गुणा भवन्ति ते निर्गुणां प्राप्य भवन्ति दोषाः अस्वाद्य तोयाः प्रवहन्ति नद्यः समुद्रमासाद्य
भवन्ते पेयाः। समीचीनं। वृत्तं यत्नेन संरक्षेत् वित्तमेति च याति च अक्षीणो वित्ततः क्षीणो वृत्ततस्तु हतो हतः। सम्यक्। श्रूयतां धर्म सर्वस्वं श्रुत्वा चैवावधार्यताम् आत्मनः प्रतिकूलानि परेषां न समाचरेत्। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाहाः परोपकाराय सतां विभूतयः। गुणेष्वेव हि कर्तव्यः प्रयत्नः पुरुषैः सदा गुणयुक्तो दरिद्रोऽपि नेश्वरैर्गुणैः समः। आरम्भगुर्वी क्षयिणी क्रमेण लघ्वी पुरा वृद्धिमति च पश्चात् दिनस्य पूर्वार्धपरार्धभिन्ना छायेव मैत्री खलसज्जनानाम्। यत्रापि कुत्रापि गता भवेयुर्हंसा महीमण्डलमण्डनाय हानिस्तु तेषां हि सरोवराणाम् येषां मरालैः सह विप्रयोगः। गुणागुणग्नेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः आस्वाद्य तोयाः प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः। अतीव उत्तमं, सम्यक् पठितवान् संकेत। एवं धन्यवादाः।